सो एतावत् पर्यन्तं वयं विभक्त्याः विषये प्रथमविभक्ति अनन्तरं सप्तमी षष्ठी प्रारम्भं कृतवन्तः, अनन्तरं सप्तमी विभक्ति, अनन्तरं पञ्चमी, द्वितीया, पञ्चमी, अनन्तरं चतुर्थी। केवलं तृतीया विभक्ति एव अवशिष्टं। क्रियापदे किञ्चित् अस्माभिः ज्ञातं। भूतकालप्रयोगः, वर्तमानकालप्रयोगः, भविष्यत्कालप्रयोगः, प्रार्थनासम्बन्धक्रियापदाः, अनन्तरं त्वान्तप्रयोगः इति ह्यः मया अस्माभिः कृतम्। अद्य तुम्मन्तप्रयोगः इति विशेषतया एकमस्ति, तदपि वयं कुर्मः अद्य, तदपि उपयोगाय भवति। अन्यत् केचन भिन्नभिन्न प्रयोगाः सन्ति, सर्वम् अद्य वयं पश्यामः। चतुर्थी विभक्तिं किञ्चित् पुनर्स्मारणं कुर्मः। पुनस्मारणं कृत्वा किञ्चित् उदाहरणानि दृष्ट्वा अग्रे गच्छामः। माता पुत्राय पायसं ददाति, पुत्राय पायसं ददाति। रामः इति यदि वदामः, चतुर्थी विभक्ति रामाय, टु, फार् आर् टु इति। आङ्ग्लभाषायाः प्रयोगं मया न करणीयं। किमर्थम् इत्युक्ते आङ्ग्लभाषायां कथं वयं वदामः तादृशं न भवति। संस्कृतभाषायां न्यूनात् न्यूनमेव तादृशस्य उदाहरणं मया दातव्यमस्ति, तस्मात् न वक्तुम् इच्छामि। पुत्राय पायसं ददाति इत्युक्ते पुत्राय ददाति, तावदेव। तस्मै, सः इति पदस्य प्रथमाविभक्ति सः अस्ति, तस्य तस्मै भवति। तस्य इति एतस्य, एषः एतस् इति पदस्य एतस्मै भवति। सर्व इति सर्वनामपदः अस्ति, तस्य सर्वस्मै भवति। एवम् अहं तस्मै अथवा सर्वस्मै पुस्तकं दत्तवान्। प्रथमदिने अहं सर्वस्मै पुस्तकं दत्तवान्, संस्कृतपुस्तकानि दत्तवान्। नूतनवाहनाय कति रूप्यकाणि दातव्यानि, हौ मच मनी शुड बी गिवन फॉर द न्यू व्हीकल इति यदि वयं प्रश्नः प्रष्टुम् इच्छामः। गुरवे नमामि। नरेन्द्र मोदी दीनजनेभ्यः, एतत् बहुवचनम्। एभ्यः इति भवति, स्त्रीलिङ्गायाम् आभ्यः इति भवति, अत्र एभ्यः इति भवति। टर्मिनेशन् एवं भवति अन्तिमे। बहून् उपकारान् कर्तुम् इच्छति। सर्वेभ्यः जनेभ्यः प्रसादं वितरयतु। वितरणम् इत्युक्ते डिस्ट्रिब्यूशन्। वितरयतु, प्रार्थनां। पूजाम् अभवत् इति चिन्तयन्तु, अन्तिमे प्रसादं सर्वस्मै वितरयतु इति वयं वदामः। तादृशस्य सर्वे द्विवचनम्, एतत्तु बहुवचनं। रामः इति पदस्य, अहं द्विवचनस्य विषये किमपि अधिकं न उक्तवान्। किमर्थम् इत्युक्ते यदि तावत् अधिक पदस्य निवेदनं करिष्यामि इतोपि कष्टं भवति इति। तत्र रामः इति अस्ति किल, तस्य रामम् इति द्वितीया विभक्ति। रामेण इति वयम् अद्य पश्यामः। रामाय इति अस्ति। प्रायः अहं मध्ये द्विवचनस्य कदापि न उक्तवान्। रामः, रामौ, रामाः इति अस्ति। द्वौ रामौ, टु। तादृशं वयं यदा अत्र रामेभ्यः इति वदामः, तस्य द्विवचनं रामाभ्यां। नमः शिवाभ्याम् इत्युक्ते शिवपार्वती। नवशिवाभ्याम् इत्युक्ते शिव तथा पार्वती इति तत्र अर्थः। किमर्थमिति द्वे तत्र सन्ति इति कारणं। तत्र सर्वं पञ्चमी सर्वम् एवं भवति। तृतीया पञ्चमी अत्र रामाभ्यां रामाभ्यां रामाभ्याम् इति भवति। अत्र रामैः रामेभ्यः रामेभ्यः इति भवति। तत् अधिकं न उक्तवान्। मध्ये किम् आसीत् तत् अहं त्यक्तवान्। तत् सर्वं द्विवचनं, टु। संस्कृतभाषायां तथा जर्मन् भाषायामेव ड्युयल् अस्ति। एकवचनं, द्विवचनम्, अनन्तरं बहुवचनम् इति। सर्वासु भाषासु एकवचनं, बहुवचनं। संस्कृतभाषायां, जर्मन् भाषायाम् अपि द्विवचनस्य प्रयोगः अस्ति। Indo-European, not European languages.
इंडो यूरोपियन लैंग्वेजेस सर्वा भाषाः सन्ति ते सर्वे either from Sanskrit नो चेत् Latin. These are the two roots. पश्यन्तु, स्माइल इति वदामः, स्मयति, स्मयति एव स्माइल अभवत्, क्रिया एव क्रिएशन अभवत्. वमति means vomiting, vamati. Vishati prave, vishati means visha is enter, that's why you need visa to enter. Sarvam Samskrita bhashayameva tatah eva. Mithya is mithya, myth is mithya. Myth iti vayam vadamah, rhythm iti vadamah, that is the rhythm. Satyam cha ritam cha satyam abhavat, that rhythm is in a way rhythm. Bahuni padani Angila bhashayam, Sanskrit, Indo-European languages sarvam. Sanskrit is one big root, Latin is the other root. Trini also, three. No, not three. Ashta. See, October, Gregorian calendar, Dasha masaha eva asan. Dwadasha masaha na asan. Anantarameva te kinchit kritavantaha. Tasmat eva, September is Sapta. October is Act. Ashta. November is Nava. December is Dasha. 10 months. I can endlessly give you English words which are coming from Sanskrit. Bahuni padhani santi. September, October, November, December is Sapta, Ashta, Nava, Dasha. So they have a 10-month calendar. Bratra is brother, Matra is mother, 3 is 3, Dve is do, to. TWO is do, actually. Sarvam atra evam tat satyameva. Indo-European languages, one of the main, this thing is Sanskrit. Bhavatu. Kinchit vakyani vadantu chaturtha vibhaktyam. Abhyasam kurmah. Abhyasa pustake kinchit vayam pashyamah. Tat purvam vayam strilingasya api kinchit punasmaram kurmah. Gauryai pustakam krinatu. युवकः तस्यै उपनेत्रं ददाति माला प्रतिदिनं दुर्गा मात्रे ऋकारान्त इत्युक्ते मात्रे इति भवति तत्र नमस्कारान् अर्पयति निवेदिता जनसेवायै आकारान्त स्त्रीलिङ्गः सेवायै भवति गौरी इति पदस्य गौर्यै भवति ईकारान्तस्य गौर्यै तस्याः इति तस्य तस्यै अभवत् ऋकारान्तस्य मात्रे इति अभवत् भिन्न भिन्न उदाहरणानि किञ्चित् तत्र स्थापितवान् अस्मि अत्र एभ्यः इति भवति स्त्रीलिङ्गेषु आभ्यः इति भवति पाठशालाभ्यः पुल्लिङ्गे एभ्यः इति भवति स्त्रीलिङ्गे आभ्यः इति टर्मिनेशन् एण्डिङ्ग् तादृशं भवति some of these patterns उपयोगाय भवति यदि वयं किञ्चित् पश्यामः मम सहोदरी पाठशालाभ्यः तस्याः सर्वाणि पुस्तकानि प्रेषितवती अस्तु किञ्चित् वयं अभ्यासं कुर्मः एतत् पुस्तके 50 अध्यायाः सन्ति 50 chapters we would have completed 35 अस्माभिः न ज्ञातमेव परन्तु 2/3 of this book we have completed. तादृशस्य सौलभ्यम् अस्ति अत्र. We have lot of homework. हाँ, कुर्वन्तु. तत्र वयं 35 अधिक 100 35 अधिक 100 135 पेज् पश्यन्तु तत्र सर्कल अस्ति पश्यन्तु सर्कल अस्ति तत्र एकः अन्यस्मै किमपि ददाति इति क्रमया उक्तमस्ति तस्य वयं प्रयत्नं कुर्मः चतुर्थी विभक्त्याः प्रयत्नः अभ्यासः भवति गणेशतः आरभ्य पितामहः जनकाय प्रसादं ददाति तत् अभवत् अनन्तरं जनकः कस्मै A is giving to B, B is giving to C, C is giving to D इति अस्ति वयं वाक्यं वदामः एकनिमिषम्
न पुत्रः ऋकारान्त न पुत्रः अकारान्त तत्र यदा कदापि तदा एव अहं वारम् उत्तमः प्रश्नः तत्र प्रातिपदिकः किम् इति अस्माभिः द्रष्टव्यमस्ति पुत्रः पुत्री पुत्र पुत्र इस् नाट् पुत्र पुत्र इस् द पुं त्रायति इति पुत्रः तत्र I'll tell you the derivation of the word putra अथवा पुत्री पुं त्रायते इति पुत्रः पंचमी पुमात् त्रायते इति वक्तव्यम् इति अहं मन्ये तत् there is one place where you will be condemned into if you don't have a child, so that one who saves you from that's why putrah अथवा पुत्री भवति त्रायते means to protect पुत्रस्य पदस्य एवमेव भवति narakam means it's a special type of a thing, so if you don't have a child you will be condemned into it, so that one which saves you from that's why putrah putri iti padasya abhavat tatra, so putra akaranta not rikaranta उत्तमः प्रश्नः ऋकारान्तः न तस्मादेव पुत्राय इति भवति एवम् अस्तु गणेशः वदतु न पश्यन्तु जनन्याः न पश्यन्तु जनन्यै ईकारान्तः गौर्यै इति मया उक्तं गौरी इति अस्ति तत्र ईकारान्तस्य दूरीकृत्वा यै इति तत्र स्थापयन्ति चेत् चतुर्थी विभक्ति भवति गौर्यै तादृशं जनन्यै जननी इति अस्ति ईकारस्य निष्कासयतु जनन् यै जनन्यै सो जनकः जनन्यै अत्र जनकः इत्युक्ते कः अर्थः जनक महाराजा न जनकः इत्युक्ते कः अर्थः भवान् वदतु न पश्यन्तु आकारान्त स्त्रीलिङ्गस्य चतुर्थी कथं भवति अत्रापि उदाहरणानि सन्ति एव पुस्तके एव सन्ति प्रीवियस् स्लैड् मध्ये अपि अस्ति अत्र एव अस्ति आकारान्त स्त्रीलिङ्गस्य चतुर्थी कथं भवति अग्रजायै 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 जननी अग्रजायै प्रसादं ददाति there is a relay going on now on the prasada अनन्तरम् एकनिमिषम् Agraja is elder, Aja is elder. Why there is no visargam here and here there is visargam? Okay. तत्युक्ते अनुजः अनुजाः न तत् अनुजः यदि अनुजाः सन्ति एवं भवति बहुवचनं भवति Anujaha is younger brother. This is some more son, but here no visargam is here. Agraja is स्त्रीलिङ्ग पुल्लिङ्ग नो अनुजाः इति अस्ति अपि वरमेव स्त्रीलिङ्गस्य बहुवचनं रमा रमाः यद् भवत्या उक्तं तदपि भवेत् अत्र तादृशं न तदपि भवेत् वदतु अग्रजा अनुजाय पुल्लिङ्गः इति कारणेन अनुजः अनुजाय रामः रामाय अनुजाय प्रसादं दत्तवती दत्तवती ददाति भवतु वर्तमानकाले अस्ति भवान् वदतु अनुजः मह्यै गौरी गौर्यै भवति किल पितामही इति अस्ति ईकारं निष्कासयतु पितामह्यै पितामह्यै प्रसादं ददाति अनन्तरं पितामही पुल्लिंग प्रयोगः पितामह इति भवति वयं पेज 136 पश्यामः
तत्र तृतीय प्रश्नः अस्ति, क्वश्चन् नम्बर् 3. तत्र पश्यन्तु, तत्र राष्ट्रपति भिन्नभिन्नजनेभ्यः पुरस्कारं कृतवान् इति अस्ति. तत्सर्वं वयं पूरयामः. राष्ट्रपतिः एव पुरस्कारं ददाति, कस्मै कीदृ दत्तवान् इति तत्र वयं पश्यामः. राहुलः उदाहरणं पश्यन्तु. राष्ट्रपति वैज्ञानिकाय पुरस्कारं ददाति एकवचनस्य, बहुवचनः वैज्ञानिकाः इति उपरि अस्ति, तस्य बहुवचनं वैज्ञानिकेभ्यः इति अस्ति. तादृशं वदतु द्वितीयवाक्यं. राष्ट्रपतिः पंडिताय पुरस्कारं ददाति. भवान् वयं बहुवचनस्य वदन्तु. पंडितेभ्यः पुरस्कारं अवार्ड् हानर् पुरस्करोति, पुरस्कारं ददाति. पंडिकेभ्यः राष्ट्रपति बालिकायै पुरस्कारं ददाति. बालिकायै स्त्रीलिङ्गस्य कारणेन राष्ट्रपति बालिकायै. भवती वदतु. अनन्तरं किं ददाति? संस्कृतं पठति भवती? वदतु तर्हि, वदतु. चत्तं पुडचुल्ल इत्युक्ते कः अर्थः? कः अर्थः? राष्ट्रपति बालिकाभ्यः पुरस्कारं ददाति इत्यस्य कः अर्थः? न जानाति? अस्तु. राष्ट्रपति गायिकायै पुरस्कारं दत्तवती. फॉर द सिंगर, फीमेल सिंगर, गायिकायै पुरस्कारम्. अनन्तरं राष्ट्रपति नैव, तस्य बहुवचनं वदतु. गायिकाः इति सन्ति किल? स्त्रीलिङ्गस्य तत् एकवचनं, बहुवचनं गायिकाभ्यः. गायिकेभ्यः पुल्लिङ्गे भवति, स्त्रीलिङ्गे गायिकाभ्यः भवति. भवती वदतु. तस्य चतुर्थी नर्तक्यै. राष्ट्रपति नर्तक्यै पुरस्कारं ददाति. नर्तकाभ्यः नैव. पश्यन्तु. नर्तकीभ्यः ईकारान्त इति कारणेन, नर्तकीभ्यः ईकारान्त इति कारणेन नर्तकीभ्यः एव. भवान् वदतु. कस्य? कवयित्रै पुरस्कारं ददाति. लेडी पोएट. कवयित्रीभ्यः पुरस्कारं ददाति. अनन्तरं भवती वदतु. अनन्तरं वदतु. राष्ट्रपतिः विसर्गस्य प्रयोगं करणीयं. राष्ट्रपतिः इति वक्तव्यं. न चतुर्थी कथं भवति? भवतु. मित्राय
मित्रम् इति नपुंसकलिङ्गमस्ति, नपुंसकलिङ्गस्य पुल्लिङ्गवत्, तस्मात् पुल्लिङ्गे राम रामेभ्यः इति वदामः, रामाय इति वदामः, मित्राय मित्राय पुरस्कारं ददाति। भवती वदतु, स्त्रीलिङ्गं वा पुल्लि? तस्मात् मित्रेभ्यः मित्रेभ्यः पुरस्कारं ददाति। अस्तु, वयम् अग्रे किञ्चित् गच्छामः। न द्विवचनं न, बहुवचनं। अकारान्त किल, तस्मात् सदा सर्वदा क्रियापद नामपदस्य अन्तं किम् इति पश्यन्तु। देयर इस् अ रेडी पैटर्न अवेलेबल। ಒಂದು शब्दम् एकं शब्दम् अकारान्ते भवन्तः जानन्ति, 1,00,000 पदानामपि तादृशमेव करणीयम्। पण्डितः इति अकारान्त पुल्लिङ्गः, पण्डितेभ्यः, तत्र नास्ति तत्र संशयः। अस्तु, वयम् अग्रे गच्छामः। किमर्थं ककारस्य नूतनप्रयोगः? पश्यन्तु पश्यन्तु कीदृशककाराः अस्माभिः कृतं पूर्वम् इति पुनर्स्मरामः। कः, हु पुल्लिङ्ग, का स्त्रीलिङ्ग, किं नपुंसकलिङ्ग, तस्य बहुवचनं के, अस्य काः, अस्य कानि, कानि पुस्तकानि। एतत् सर्वं ककारस्य प्रथमम् अस्माभिः ज्ञातम्। अनन्तरं कति, संख्यासम्बन्धविषयः, कति पुस्तकानि अस्ति, कति छात्राः अत्र सन्ति, नम्बर् रिलेटेड्, हौ मेनि, संख्यासम्बन्धः। अनन्तरं कदा, समयसम्बन्धः, कदा आगच्छति, कदा आगच्छति, कदा रैल् यानम् आगच्छति इत्यादि प्रश्नाः, टैम् रिलेटेड्, कदा, कुत्र, भवान् कुत्र अस्ति, भवती कुत्र निवसति, पाठशाला कुत्र अस्ति, चिकित्सालयः कुत्र अस्ति, देवालयः कुत्र अस्ति। अनन्तरं किम् अस्माभिः ककारस्य कृतं, कुतः, फ्रम् वेर्, पञ्चमी विभक्ति ह्यः अस्माभिः कृतं, तत्र कुतः, कुतः भवान् आगच्छति, अहं जेपी नगरतः आगच्छामि, कुतः एतत् आनीतवान्, अहम् आपणतः आनीतवान्, ये वस्तूनि पुष्पाणि कुतः आनीतवान्, उद्यानात् आनीतवान्, कुतः, एतावत् एवं पृष्टवन्तः। अनन्तरं किमर्थं, वै, चतुर्थ्याम् आगच्छति, चतुर्थी विभक्त्यात् आगच्छति, फार् वाट् पर्पस् इत्यपि वक्तुं शक्नुमः। किमर्थं, वै, किमर्थं भवन्तः अत्र उपविशन्तः, किमर्थं भवन्तः अत्र आगतवन्तः, वयं सर्वे अत्र संस्कृतपठनार्थम् आगतवन्तः। आर्तम् इति एकः प्रयोगः अस्ति, अहं तस्मिन् विषये इदानीम् एव वदामि। किमर्थं मीन्स् वाट् फार् आर् वै, वाट् फार् इस् बेटर्, वाट् फार् इस् अ मोर् अप्रोप्रियेट् नियरेस्ट् इंग्लिश् इति वक्तव्यं, परन्तु किमर्थम् इति ककारस्य प्रश्नः अस्ति। तत्र अर्थम् इति एकं टर्मिनेशन् अस्ति, तत् चतुर्थी विभक्ति, तादृशम्। कुतः इति तः इति पञ्चमी विभक्त्याः टर्मिनेशन्, तः इति पञ्चमी विभक्ति, तस्मात् ककारस्य यदि वयं तस्य संयोज्य वदामः, फ्रम् इति भवति। किमर्थम् इति चतुर्थ्याम् आगच्छति, तस्मात् फार्, वाट् फार्, फार् तस्मै ददामि, ऐ विल् गिव् इट् फार् मै सन्, एवं वदामः किल, तस्मात् एव तत्र वै अपि इति वक्तुं शक्नुमः, परन्तु एतत् चतुर्थी विभक्त्यात् आगच्छति। चतुर्थी विभक्त्या न विभक्ति, तस्मात् तस्य विभक्ते आगच्छति, विभक्त्याः आगच्छति, विभक्ति
विभक्ते आगच्छति पञ्चमी भवतु तत् किमर्थम् इति तस्य वयं किञ्चित् पश्यामः. एतत्तु न्यूट्रल्, दे आर् इन्डिक्लैनबल्. संस्कृते केचनाः यु केनाट् डिक्लैन् इट्. इन्डिक्लैनबल् इत्युक्ते विभक्त्यां न भवति. इत्युक्ते कति इति पदस्य प्रथमा विभक्ति द्वितीया विभक्ति न कर्तुं शक्नुमः. अव्ययीभावः. यु केनाट् डिक्लैन्, दे आर् आल् इन्डिक्लैनबल्. तस्य प्रथमा बहुवचनम् इत्यादि कर्तुं न शक्नुमः. सर्वं तादृशमेव. अव्ययीभावः, इट् केनाट् बि डिक्लैन्ड्. दीस् आर् आल् डिक्लैनबल्. तस्मात् एव कः इति तस्य द्वितीया विभक्ति कं भवति, तृतीया विभक्ति कस्मात्, चतुर्थी कस्मै भवति. कुतः, इतः एव आगतं. कुतः इति अस्ति, कस्य, कस्य पुत्रः, एवं कस्मिन्, कस्मिन् प्रदेशे, सप्तमी. एतत् सर्वं विभक्ति कर्तुं शक्नुमः. देट् इस् काल्ड् व्ययीभावः. एतत्तु अव्ययीभावः. भवान् किमर्थं वेगेन धावति? सो वै अपि तत्र उपयोगः भवति एव. फार् वाट् वै इति आङ्ग्लभाषायाम् अस्माभिः न चिन्तनीयं. तथापि किमर्थं वेगेन धावति, वै आर् यु रनिङ्ग् फास्ट् इति यदि वयं पृच्छामः किमर्थम् इति ककारस्य प्रयोगः भवति. रमा किमर्थम् एतानि वस्तूनि आनीतवती, रमा किमपि वस्तूनि आनीतवती. अहं पृच्छामि किमर्थम् आनीतवती, फार् वाट्, वै इति अपि वक्तुं शक्नुमः. तत्र फार् वाट् पर्पस् इति वक्तुं शक्नुमः. भवत्यः सर्वाः, पश्यन्तु विशेषविशेषणपदस्य प्रयोगं पश्यन्तु. भवत्यः इति स्त्रीलिङ्गस्य बहुवचनं. तस्मात् सर्वाः, सर्वा इति स्त्रीलिङ्ग एकवचनस्य बहुवचनं सर्वाः. प्रथमा विभक्त्याम् अस्ति, प्रथमा विभक्त्यां बहुवचने अस्ति. विशेषविशेषणपदस्य विभक्ति लिङ्ग तथा वचनम् एकवचनं बहुवचनं सर्वं समानतया भवितव्यं. प्रयोगे एतत् प्रौढता भवति. भवत्याः सर्वाः, प्राप्तवत्यः. क्रियापदः अपि कर्ता बहूनि सन्ति इति क्रियापदमपि तत्सम्बन्धमेव. कर्ता इस् हियर्, दिस् इस् द एक्ट् आफ् गेटिङ्ग् इस् द क्रिया. तस्मात् एतत् समानतया कर्ता तथा क्रियापदस्य अपि सम्बन्धः सदा भवति एव. Somebody has distributed money to all of them. What for we don't know. So एतत् सर्वम् अस्माभिः दृष्टमासीत्. कथम् अस्माभिः कृतं, कथं न कृतं स्यात्. कथम् इति एकः ककारः अस्ति. कथम् अस्ति भवान्, हाउ आर् यू, कथम् अस्ति, कक्षा कथम् अस्ति, संस्कृतकक्षा कथम् अस्ति, संस्कृतकक्षा कथम् अस्ति, तस्य चलचित्रं कथम् अस्ति आसीत्, हाउ वास् इट् इति वयं पृच्छामः किल. हौ इति तस्य कथं भवति, कथमपि अस्माभिः न ज्ञातं स्यात्. कथम् इति न, एतत् इन्डिक्लैनबल्. कथम् आसीत् इत्युक्ते हौ वास् इट्, कथम् अस्ति इत्युक्ते हौ इस् इट्, कथं भविष्यति इत्युक्ते हौ इट् विल् बि. तत्र कालस्य प्रयोगः अत्र नास्ति, क्रियापदे अस्ति. कथम् आसीत् इति यदि वयं पृच्छामः तर्हि वि आर् सेयिङ्ग् हौ वास् इट्. कथम् अस्ति इति यदि वयम् अस्ति इति पदस्य प्रयोगं कुर्मः वर्तमानकालः अभवत्. हौ इस् इट्. कथं भविष्यति, श्वस्तन कक्षा कथं भविष्यति, हौ विल् बि टुमारोस् क्लास्. श्वस्तन कक्षा कथं भविष्यति, सा कथम् अस्ति. तत्र भवान् पश्यन्तु कथम् इति अस्ति. अत्र किम् उपयोगं कुर्वन्ति, अत्र किम् उपयोगं कुर्वन्ति इति भवतः. कक्षा कथम् आसीत्, रमा कथं गतवती, हाउ डिड शी गो. तत्र स्त्रीलिङ्गं, तस्मात् अत्र अपि स्त्रीलिङ्गं. रमा कथं गतवती, रामः कथम् आगतवान्, हाउ डिड रामा कम्. रामः इति कर्ता पुल्लिङ्गे अभवत्,
तस्मात् क्रियापदमपि क्रियापदम् अत्र अस्ति एतत् इन्डिक्लैनबल् एतत् प्रश्नस्य तस्य प्रयोजनं प्रश्नमेव तत् किं पृच्छति कः पृच्छति कस्मिन् विषये पृच्छति अन्य सर्वम् अन्यत्र अस्ति एतत् पदं केवलं प्रश्नस्य प्रयोजनाय तस्मात् भवान् किं तत्र स्थापयति इति तत् उद्देश्य अर्थः अन्यथा भवति लिङ्गस्य विषये वा वचनस्य विषये वा सर्वम् अन्यत्र अस्ति अत्र न एतत् इन्डिक्लैनबल् भवन्तः सर्वत्र तादृशमेव भवन्तः कुत्र गच्छन्ति तत्र कुत्र विषये लिङ्ग नास्ति विभक्ति नास्ति किमपि नास्ति भवन्तः इति यदा वयम् उक्तवन्तः क्रियापदस्य बहुवचनं भवति किमर्थं भवन्तः इति भवान् पदस्य बहुवचनं भवन्तः कुत्र इति एवं वदामः गच्छन्ति इति वदामः गच्छति वा गच्छामि वा न वदामः वयं कुत्र गच्छामः वयम् इत्युक्ते उत्तमपुरुषस्य बहुवचनं तस्मात् गच्छामः तत्तु अन्यत् एतत् सर्वम् इन्डिक्लैनबल् तस्य प्रयोजनं प्रश्नस्य मुखान्तरं प्रदर्शयति तावदेव एतत् सर्वं बहु उपयोगाय भवति सम्भाषणसमये वा किञ्चित् कोऽपि यस्य कस्यापि तत्र पूर्वसंशोधनं भाषाविषये कृतम् अस्ति तत् किं वदति चेत् यदि केचनाः उपविश्य परस्परं सम्भाषणं कुर्वन्ति यत्र कुत्रापि पश्यन्तु यदि वयं मिलित्वा उपविश्य सम्भाषणं कुर्मः 70% 70% प्रश्नसम्बन्धविषयाः एव चिन्तयन्तु भवन्तः when few people sit down and talk 70% is only question सम्भाषणस्य वर्धनं प्रश्नद्वारा एव भवति यदि अहं न किमपि न पृच्छामि भवती न उत्तरं न ददाति एव वयं तूष्णीं मौनो व्याख्य परब्रह्मतत्त्वं विवाहनम् इति वयं उपविशामः तावदेव भवति तस्मात् एव एतत् बहु उपयोगाय भवति एतत् सर्वं प्रश्नस्य विषयः सम्भाषणस्य वर्धनं कदा भवति अहं किमपि पृच्छामि तस्य उत्तरं ददाति अथवा पुनर्पृच्छति तस्य अहम् उत्तरं दत्त्वा पुनरेकवारं पृच्छामि एवमेव अग्रे गच्छति सम्भाषणस्य शैली एषा अस्ति तस्मात् एतत् सर्वं बहु लाभाय भवति मनसि स्थापयन्तु उपयोगाय भवति अस्तु किञ्चित् वयं चित्रं दृष्ट्वा किञ्चित् किमपि वदामः कस्य कस्य इति पदमस्ति तत् कः इति पुल्लिङ्गस्य वा अथवा किम् इति नपुंसकलिङ्गस्य वा षष्ठी विभक्ति भवति तस्मात् षष्ठी विभक्ति इस् अबौट् ओनर्शिप् मम मैन् सो कस्य पुस्तकम् एवम् इट् अटैचस् सम् ऑब्जेक्ट टू अ पर्सन न तादृश सम्बन्धः भवति षष्ठी किमपि वदन्ति इतः वयम् आरम्भं कुर्मः लेविन् छात्राः किं भवति चतुर्थी परीक्षा इति आकारान्त स्त्रीलिङ्गः अस्ति छात्राः परीक्षायै पुस्तकानि पठन्ति न इदानीं पठन्ति छात्राः इति कारणेन पठन्ति पठति न पठन्ति भवती वदतु पुस्तकालये सा वदति पुस्तकालयमिति लैब्ररी इति पुस्तकालये सप्तमी विभक्ति पुस्तकालयस्य सप्तमी विभक्ति पुस्तकालये इन् द लैब्ररी वदतु बहवः उत्पेटिकाः सन्ति जर्ज् बह्वाः उत्पेटिकाः बहवः इति पुल्लिङ्गः बह्वाः इति स्त्रीलिङ्गः बहूनि इति नपुंसकलिङ्गः बह्वाः ममपि अभ्यासम् अधिकं नास्ति तस्मात् यदा कदापि तादृशस्य भेदाः सन्ति बहवः छात्राः बहूनि इति नपुंसकलिङ्गं भवति किल बहवः छात्राः ग्रन्थालये इन् द लैब्ररी ग्रन्थालये
न मौनेन पठन्ति मौनं पठन्ति मौनेन अपि न भवति मौनं पठन्ति श्रीदिति बहुदिनानि न आगतवती वदतु ते छात्राः तूष्णीम् उपविशन्ति ते छात्राः तूष्णीम् उपविशन्ति तूष्णीं मीन्स् सैलेन्स् सैलेण्ट्लि ते छात्राः तूष्णीम् उपविशन्ति माता वदतु तस्मिन् चित्रे सप्ते शून्य रौण्ड् शून्य न रौण्ड् अत्र पश्यतु अत्र सर्वं भवति चित्रपदकोष्ठं पश्यतु शेप्स् विल् बि देर् द्वे न कति सन्ति स्था किमपि सन्ति इति वदतु पुस्तकालये सूचनाफलकापि अस्ति कुत्र अस्ति सूचनाफलक नास्ति कस्य वामभागे वामभागे इत्युक्ते यस्य कस्यापि रेफरेन्स् आवश्यकं कस्य वामभागे मम वामभागे भवतु तत् अङ्गीकरोमि एतया दृष्ट्या यदि अहं पश्यामि मम वामभागे इति वदति तत् अङ्गीकरोमि भवतु एकनिमिषम् अस्ति वा तत्र सूचनाफलक भवतु अहं विश्वसामि कोऽपि नास्ति सन्ति उत्तमः प्रश्नः प्रप्रथमतया अक्षरः उत्तमरीत्या एकं वाक्यम् उक्तवती अस्मिन् ग्रन्थालये कति छात्राः सन्ति इति सा पृच्छति उत्तमं वाक्यं गणनं कृत्वा वदतु पश्यतु सः अन्यत् प्रश्नः अपि पृष्टवान् बहवः छात्राः अत्र तिष्ठति किमर्थम् उत्तमः प्रयोगः भवान् वदतु साहाय्यं करोति सर्वे छात्राः एकबालिका उपरि पश्यति एषा उपरि पश्यति इति वदति उत्तमं वाक्यं सर्वे छात्राः छात्रेषु अमङ्ग सप्तमी बहुवचनं सर्वेषु छात्रेषु एका बालिका उपरि पश्यति उत्तमम् उपरि पश्यति भवान् वदतु भोः प्रदेश एकः गोल् उत्पेटिका किमर्थं एम्टी अस्ति इति रिक्तं किं वक्तुम् इति अहं जानामि रिक्तम् इति वक्तुं शक्नुमः तत्र कोऽपि न उपविष्टवन्तः किमर्थम् इति अपि प्रष्टुं शक्नुमः एकनिमिषं रिक्ताः इति वक्तुं शक्नुमः तत्र पश्यन्तु परीक्षा इति स्त्रीलिङ्गं तस्मात् कस्य परीक्षार्थम् इति न वक्तव्यं किं वक्तव्यं न परीक्षार्थम् इति वदति किल चतुर्थी तस्मात् ककारस्य किं करणीयं का इति का परीक्षा प्रथमा विभक्ति परीक्षार्थं यदि भवन्तः चतुर्थीं परिवर्तयति का इति पदस्य अपि चतुर्थीं करणीयम् अवगतं तत् किञ्चित् कालेन भवति तथैव किञ्चित् प्रयोग अभ्यासेन भवति विशेषपदस्य सर्वं समानतया भवितव्यम् इति मया उक्तं भवती वदतु सागति तस्मिन् चित्रे छात्राः विमर्शां कुर्वन्ति करोति छात्राः इति कारणेन कुर्वन्ति बहुवचनं करणीयं छात्राः बहवः किल तस्मात् भवति अस्तु अनन्तरं भवती अनन्तरं वयम् अग्रे गच्छामः चित्रे सप्त
आयतम उत्पीठिका सन्ति। चतुरंगस्य आयतं वा भवतु कृपया सर्वे छात्राः परीक्षाय फॉर एग्जाम परीक्षार्थम् अथवा परीक्षायै इति वक्तव्यं सतृति अभ्यासं कुर्वन्ति उत्तमं सर्वे छात्राः परीक्षायै अभ्यासं कुर्वन्ति फॉर द पर्पस ऑफ द एग्जामिनेशन फ्रॉम द टॉप उपरितः पंचम तत्र तः इति यदि वयं नामपदस्य अटैच कुर्मः पंचमी प्रयोगः भवति चेन्नैतः बेंगलूरु पर्यन्तम् अहं पद्भ्याम् आगतवान् तादृशं मुद्रितम् आसीत् रिजिस्टर्ड आई मीन रेकॉर्डेड मुद्रणं सा उत्तमवाक्यम् उक्तवती एतत् चित्रम् उपरितः मुद्रितम् अस्ति they have taken the photo from the top अस्तु अग्रे गच्छामः वयं अस्तु तुमन्तप्रयोगः इति विशेषप्रयोगः अस्ति त्वान्तप्रयोगः इत्युक्ते प्रथमम् एकं क्रिया अस्ति अनन्तरं द्वितीयक्रिया अस्ति उपोपि सीक्वेन्स् अस्ति अहं गृहं गतवान् भोजनं कृतवान् अहं गृहं गत्वा having gone to the house गृहं गत्वा भोजनं कृतवान् तत् त्वान्त प्रयोगः तत्र ल्यप् इति अपि अस्ति विसर्गस्य अस्ति चेत् यकारः भवति निर्गत्य इति भवति निर्गत्वा न भवति निर्गत्य इति भवति ह्यः अस्माभिः तद् ज्ञातम् इदानीं तुमन्त प्रयोगः इति इतोपि विशेषः एतत्तु अहम् आचार्यं द्रष्टुं गतवान् अहं टु सी टु इति वयं वदामः किल अहं भोक्तुम् इच्छामि I want to eat अहं भोक्तुम् इच्छामि अहम् आचार्यं द्रष्टुं तस्य गृहं गतवान् तुमन्त प्रयोगः इति क्रियापदस्य अन्तिमे तुम गन्तुं पठितुम् अहं प्रतिदिनं संस्कृतं पठितुम् इच्छामि इतः परम् अहं प्रतिदिनं संस्कृत अभ्यासं कर्तुम् इच्छामि इति अहं विश्वसामि तत्र वयं पश्यामः तत् अन्तिमे अस्ति अत्र पश्यन्तु अन्तिमपङ्क्तिं पश्यन्तु सर्वं तुमन्तप्रयोगः अन्तिमपङ्क्तिं यदि भवन्तः पश्यन्ति सर्वं तुमन्तप्रयोगः अस्ति वयम् इतः विवेकानन्दमहोदयः आरभ्य प्रत्येकं स्वीकृत्य वाक्यं वदामः गन्तुं Where do you want to go? Gantum, to go. Bus station. Gantum. न अहं न राम सीता अपि वक्तुं शक्नुमः न केवलं भवन्तः भवतु अहं प्रतिदिनं पठितुं इच्छामि प्रयत्नं करोमि किमपि वक्तुं शक्नुमः गणेश पतितुं नैव तादृशं न you have no desire to make to fall. The phala must have the desire to fall. You can't have a desire to fall. Avagatam? Bhavata adhikarah nasti tatra. Kapihi Kapihi varam varam patitum prayatnam karoti. Sishuhu varam varam patitum prayatnam karoti. Yada kinchit uttaya prayatnam karoti. वारं वारं पतितुमेव प्रयत्नं करोति इति वक्तव्यं किमर्थम् अहं भोः अन्यस्मिन् विषये वदन्तु सर्वे भवन्तः विषये एव वदन्ति अहंतः वयं बहिर्गच्छामः मम पुत्रः इति वदतु भोः
सदा क्रीडितुम् इच्छामि इच्छामि कथं भवति अहं न पुत्रः किं भवति क्रियापदम् मम पुत्रः सदा नो चेत् मम पुत्रः सदा दूरदर्शनं द्रष्टुं कंप्यूटर गेम्स क्रीडितुम् इच्छति भवतु अजीतः वक्तुं किमपि वक्तुम् इच्छति अहं कथा वक्तुम् इच्छति अहम् इत्युक्ते इच्छति कथं भवति भोः अहम् इत्युक्ते किं वक्तव्यम् इच्छामि इति वक्तव्यं तस्मादेव अहं विषये न वदतु अन्यस्य विषये वदतु भवतु संस्कृत क्लास् नो पातुम् इत्युक्ते टु ड्रिङ्क् वदतु वदतु अहं संस्कृत क्लास् मित्र मेलितुं मित्रं मेलितुम् इच्छामि मित्रं मेलितुम् इच्छामि त्वान्तप्रयोगस्य उपयोगं कृत्वा तुमन्तप्रयोगमपि कर्तुं शक्नुमः अहं मम आचार्यस्य गृहं गत्वा तेन सह सम्भाषितुम् इच्छामि त्वान्तप्रयोगः अनन्तरं तुमन्तप्रयोगः पश्यन्तु अहं मम आचार्यस्य गृहं गत्वा तेन सह सम्भाषणं कर्तुम् इच्छामि त्वान्त अस्ति अनन्तरं तुमन्त अस्ति अस्तु वदतु लेखितुं लेखितुं मम मित्रं आङ्ग्लभाषायां भाषेण न वदतु अनन्तरं निवारणं करिष्यामि भाषायां पुस्तकं लिखितुं भाषया तृतीया एव भवति सत्यं भाषया एकं पुस्तकं लिखितुं इच्छावः द्वौपि भवान् तथा सखी मिलित्वा मित्र वदति लिखति भवान् लिखति मित्र देन् लिखति किमर्थं वः एण्ड् आल् दोस् कमिङ्ग् इच्छति इच्छावः न इच्छति तावदेव लेखितुं नेतुं टु लीड् नेतुं तत्र अहं डिरैव् कृत्वा किञ्चित् सूत्राणि स्वीकृत्य डिरैव् करणीयं सर्वं डिरैव् कर्तुं शक्नुमः प्रधानमन्त्री देशानां भवतु देशानाम् इति भवतु देशस्य जनानाम् इति वक्तव्यं भवतु चिन्ता न द्रष्टुं मम मित्रम् अहं मम सोरि अहं मम मित्रं दृष्टं तस्य सह दीर्घवार्तालापं कृतवान् दृष्ट्वा तत् त्वान्तप्रयोगं वदन्ति हेविङ्ग् मेट् हिम् यू हेड् अ लाङ्गर् कन्वर्सेशन् तत्तु त्वान्तप्रयोगः मम मित्रं दृष्ट्वा दीर्घ सम्भाषणं कृतवान् हेविङ्ग् मेट् हिम् यू हेड् अ लाङ्ग् कन्वर्सेशन् द्रष्टुम् इच्छति किल गत्वा द्रष्टुम् इच्छामि इति अपि वक्तुं शक्नुमः मित्रं द्रष्टुम् इन् आर्डर् टु मीट् मै फ्रेण्ड् अनन्तरं किं भवति तस्य गृहं गच्छतवान् तस्तावत् उत्तमम् अहं मम मित्रं द्रष्टुं तस्य गृहं गतवान् वण्डर्फुल् साल्व्ड् सर्वे छात्राः आचार्यं प्रश्नाः प्रष्टुं शक्नुवन्तः प्रश्नान् प्रष्टुं अहं वैश्वानरः भूत्वा एण्ड्स् वित् चतुर्विधं दट् इस् कमिङ्ग् अण्डर् दिस् नैव तत्तु अन्यत् पृच्छतु
अक्षरायाः इदानीम् इतोपि आसक्तिः अत्यधिकम् इतोपि 10 दिनं मया क्लास् करणीयमस्ति इदानीमेव तस्य निद्रात् बहिरागतवती अस्ति भवतु अहं लेखिकाः भवितुम् इच्छामि शी वाण्ट्स् टु बि अ रैटर् उत्तमं करोतु माता वदतु अनन्तरं भवितुं मेलितुं टु मीट् No, all that is melitum only. Icha. That is like is icha. Mitrani. Melitum. Ichami. Both. Sarve janaha durgunan tyaktum na ichanti. न इच्छन्ति न प्रयत्नं कुर्वन्ति इच्छन्ति एव परन्तु प्रयत्नं न कुर्वन्ति इति अहं मन्ये नैव इच्छा तु अस्ति एव परन्तु प्रयत्नः नास्ति भवतु नाम गृहं गत्वा त्वान्तप्रयोगः किं फलम् इति वदतु भोः वि आर् वेरि आङ्क्षियस् आम्रफलं दाडिमीफलं विशेषतया इदानीम् अस्ति इति अहं पोमग्रानेट् भवतु अहं संस्कृतं वक्तुमपि च वक्तुं अहं संस्कृतं ज्ञातुं सरलतया वक्तुमपि च शिबिरम् आगतवती उत्तमं मीनाक्षी कर्तुं किं कर्तुं ककारस्य वाट् इति किं भवति किल कर्तुं सत्यमेव कार्यालये कार्यं कर्तुं ओ कार्यं कर्तुं कार्यालयं गतवती शास्त्रीयसङ्गीतं श्रोतुम् इच्छामि अद्य वाक्ये पश्यन्तु विशेषतया वाक्यनिर्माणं भवति अहं श्रोतुम् इच्छामि अहं शास्त्रीयसङ्गीतं श्रोतुम् इच्छामि अहम् अद्य शास्त्रीयसङ्गीतं श्रोतुम् इच्छामि दिस् इस् हौ द बिल्डिङ्ग् आफ् द सेण्टेन्स् वाक्यनिर्माणस्य वैशिष्ट्यं पश्यन्तु तादृशं वयं पश्यामः सुदीर्घवाक्यानि वक्त्वा वयं गच्छामः अन्तिमः तदनन्तरं वयम् अग्रे गच्छामः भिक्षुकाय यदि पुस्तकं ददाति सः किं करोति इति अहं न जानामि सः वेट् कृत्वा किञ्चित् धनं किमपि प्राप्स्यसि परन्तु अन्यत् वक्तुं शक्नुमः अहं मम पुरातनपुस्तकान् दीनछात्रेभ्यः दातुम् इच्छामि भिक्षुकाय यदि ददाति तस्य वाल्यू सः न जानाति एव भवतु वाक्यं तु उत्तमं वाक्यस्य तत्र क्लेशः नास्ति अन्यथा अहम् उक्तवान् तावदेव यस्य दीनदयाळु दीनबन्धु सर्वं भवति किल अस्तु अहं कपाली चलच्चित्रं द्रष्टुम् इच्छामि इदानीन्तन चर्चा सर्वं कपाली मध्ये एव अस्ति इति मया श्रुतं तस्मात् तत् अत्र स्थापितवान् अहं काशीक्षेत्रे सर्वे जनाः स्नानं कर्तुं नदीं गच्छन्ति अहं संस्कृतं पठितुम् एतावत् न आरब्धवान् I have not started studying Sanskrit until now
एतावत् न आरब्धवान् संस्कृतं पठितुं न आरब्धवान् आरब्धवान् आरभ्य आरभ्य इस् लेप् आरभ्य आरभ्य इस् आरब्धवान् तत्तु अन्यत् आरभ्य तु अन्यत् आरब्धवान् एतत्तु बकार ऐ थिङ्क् एवं भवति रामः तस्य मित्रं मेलितुं भाग्यपुरीतः कल्याणपुरीम् आगतवान् भाग्यपुरी इत्युक्ते हैदराबाद् अस्ति कल्याणपुरी इत्युक्ते बेङ्गलूर् अस्ति तस्मात् तः तदपि उपयोगं कृतवान् अहं तस्य मित्रं मेलितुं भाग्यपुरीतः कल्याणपुरीम् आगतवान् सुदर्शना संस्कृतं पाठयितुं मां बहुवारं पीडितवती तत्र I think there is a typos. No, really. सुदर्शना इति एका छात्रा ह्यः वर्षे एव सा उत्तीर्णा अभवत् सा वारं वारम् आगत्य कृपया 3 क्रेडिट् कोर्स् कुर्वन्तु संस्कृतमध्ये इति बहुवारम् उक्तवती तदर्थमेव अहं कृतवान् तस्य कक्षायाम् अहं तत् उक्तवान् आसम् तस्यां कक्षायां मया एतद् उक्तं सत्यमेव लास्ट् इयर् शी ग्राजुयेटेड् पठितुम् इस् टु रीड् पाठयितुम् इस् टु टीच् छात्राः सर्वे भोक्तुं पिज़्ज़ा गतवन्तः किम् अभवत् गतवन्तः I don't know what विसर्गस्य लोपः अभवत् अत्र तिकारः I don't know what is happening यदि भवन्तः सर्वे सम्यक् अभ्यासं कुर्वन्ति यदि तर्हि प्रयोगं करिष्यामि पश्यन्तु यदि भवन्तः सर्वे सम्यक् अभ्यासं कुर्वन्ति तर्हि संस्कृतपण्डिताः भवितुम् अर्हन्ति यदि तर्हि तुमन्तप्रयोगः सर्वमस्ति अत्र एलिजिबल अर्ह you will become eligible to be a pandit means you will become we won't use the Sanskrit asset because it is of Sanskrit pandit of Sanskrit there is no need pandit Sanskrit pandita is enough तत्तु समानपदं तत् अत्र डैश करणीयं मया संस्कृतपण्डिताः इति समासपदं यद् भवता उक्तं सत्यमेव ओके तत् हैफन् मया करणीयं तत् एकमेव पदं सत्यं उत्तमवाक्यं भवान् तिरुपति देवालय गत्वा श्री वेङ्कटेश्वरः द्रष्टुं देवालयं गत्वा फस्ट् सेण्टेन्स् पश्यामि Tumanta, there is a change in the actual tha. There is no tha there. So what rules are going to apply? Drashtum, drashta plus tum became drashtum. So the rest of the is no, just ta will become ta. Sandhi ta become ta. Ta become ta. Stosta stunastuhu iti ekam sutram asti. Shakara iti asti iti karanena Shakara will become Shakara, then because of Shakara Takara will become Takara. Evam abhavata sarvam vyakaranasya vishayah. So samasa padameva tat so hyphen karaniyam. Bahir gacchama iti anya arthamapi asti. Tattu anyam. Bahir gacchama means let us go. Bahir gacchama means we all go. Gacchama iti means let us go. गच्छामः इत्युक्ते वर्तमानकालः एतत्तु विधि लोट् भवति गच्छामः इति तत्र किमर्थम् इति मया उक्तं किल चतुर्थी इति तादृशमेव द्रष्टुम् इति न वक्तव्यं दर्शनार्थं स्नानं कर्तुं स्नानार्थं पठितुं पठनार्थं मेलितुं मेलनार्थं पठितुं पाठयितुं पाठनार्थं तत्र तः इति पञ्चमी अहम् उक्तवान् तः इति उक्त्वा पञ्चमी कर्तुं शक्नुमः इति तादृशम् अत्र अर्थम् इति यदि वयम् उपयोगं कुर्मः चतुर्थी भवति
अन्य क्रिया कृतन्तस्य अर्थम् इति वयं योजयामः चतुर्थी भवति एवमपि कर्तुं समापनार्थं समापयामि समापनार्थं समाप्तुम् उभयोपि समानः एव तुमन्तं अर्थम् उपयोगं त्वान्तं यवन्तं सिमिलर् तत्तु विसर्गस्य विषयः ल्यप् प्लस त्वा त्वा इति पठित्वा यवन्तं प्रक्षाल्य तत्र उपसर्गः अस्ति इति ल्यप् समानं न तत् अन्यत् यदि क्रियापद मीनिंग इज सेम परंतु पठित्वा इति तस्य पठ्य इति वक्तुं कदापि न शक्यते समानतया वक्तुं न शक्यते तत्र यदि उपसर्गस्य प्रयोगः भवति ल्यप् भवति गत्वा गत्य इति न वक्तुं कदापि न शक्यते आगत्य निर्गत्य अवगत्य तत्र उपसर्गकारणेन ल्यप् भवति समानं न एवम् अर्थं समानं परन्तु एकस्य तादृशं न कर्तुम् अत्र एकस्य अन्यथा कर्तुं शक्नुमः अस्तु तृतीया विभक्तिं पश्यामः अन्तिमः सर्वम् अस्माभिः कृतं तृतीया एव साधकतमम् इति पाणिन्याः सूत्रम् अस्ति तत्र साधकतमम् इति तृतीया विभक्त्याः दट् इस् तत्र पश्यन्तु रामः रामम् अनन्तरं रामाय अस्माभिः चतुर्थी रामात् इति अस्माभिः पञ्चमी अपि दृष्टं रामस्य प्रथमतया एतदेव वयम् अनन्तरं रामे इति अस्माभिः कृतम् अवशिष्टम् एषः एव रामेण रामेण नो बै इट्स् इन्स्ट्रुमेण्टल् बै इन्स्ट्रुमेण्ट् बै राम वास् द इन्स्ट्रुमेण्ट् इन् किल्लिङ्ग् रावण रावणः रामेण हतः बै किल्ड् रावण वास् किल्ड् बै राम इति वदामः किल एवं तत् कर्मणि प्रयोगे भवति अन्यत् वयं पश्यामः बालकः अहम् उक्तवान् बालकः लघु लघु बालकः रक्तं कन्दुकं ताडेन प्रथमदिने मया उक्तं तद् दण्डेन द इन्स्ट्रुमेण्ट् वास् द बैट् प्रथमदिने अहं पदस्य अहं स्माल् बाय् वित् द स्माल् बैट् हिट् द रेड् बाल् तदेव अहं तत्र स्थापितवान् अस्मि बालकः दण्डेन कन्दुकं ताडितवान् बालकः ताडितवान् किं ताडितवान् कन्दुकं केन उपहारेण दण्डेन so tritiya vibhakti is it facilitates it's called instrumental आंग्ल भाषायां instrumental case iti vadanti it is instrumental in doing the job better साधकतमम् इति पाणिनि वदति तस्य सूत्रम् एवम् अस्ति साधकतमम् इति अस्ति to make it better तृतीया एवम् अहं विमानेन देहलीं गतवान् उत्तमं वाक्यं विमानेन देहलीं गतवान् my going is facilitated by the aeroplane is the instrument उत्तमं वाक्यं विमानेन गतवान् पद्भ्यां गतवान् by walk पद्भ्यां तस्मादेव द्विवचनं object is द्वितीया विभक्ति so all of the cases can be applied for both तस्य प्रयोगस्य विषयः यदि ऑब्जेक्ट भवति द्वितीया विभक्ति भवति यदि कर्ता भवति सब्जेक्ट भवति प्रथमा विभक्ति भवति तदेव अहं वारं वारं वदन् अस्मि अत्र बालक अत्र व्हाट इज द सब्जेक्ट बालकः दण्डेन कन्दुकं ताडयति subject is balaka प्रथमा विभक्ति subject is always प्रथमा विभक्ति what is the object there danda is not the object kandukam dandam is the instrument Rajavan Mahodaya Datram Inasarsti Sthapitam what is it Rajavan Mahodaya Datram Datram means Datum
To give. No, dattva, having given he established in a person. Dattva iti uktava. Asya, chat atra ukaranta pullinga. Guruna. Anjalina andate. अंजलि मुद्रा इति एतत्तु अंजलि मुद्रा किमर्थम् इत्युक्ते अं जलयति इति अंजलि मुद्रा. Somebody does like this, you will melt. Somebody does like this, we will melt. Am jalayati, it waters. Tasmad etat anjali abhavat. Anjali mudra. Am jalayati iti anjali mudra. Pashyantu yakopi यावत् द्वेषः भवतु सः एवं करोति एकनिमिषं वयं तं त्यजामः. तस्मादेव अंजलि मुद्रा इति अंजलि मुद्रया इति सा वदति. भगवन्तं वयं प्रार्थयामः इति. उकारान्तस्य पश्यन्तु उकारान्तः गुरुः इति उकारान्तः. उकारान्तस्य एवं भवति. तत्र पश्यन्तु तत्र अवगम्यते. धीमः गतया गतया. शिशुः केन कारणेन उच्चैः रोदति? प्रश्नः. शिशुः अत्र पश्यन्तु कारणेन इति तृतीया विभक्ति. केन कारणेन तदपि तृतीयम् अस्ति. कः इति पदस्य केन. कः इति पदस्य तृतीया विभक्ति केन. तस्मात् एतत् तृतीयम् अस्ति एतदपि तृतीयम् अस्ति. केन कारणेन. बिकास् दिस् इस् डिस्क्रैबिंग दिस् adjective. केन कारणेन उच्चैः रोदति. What reason? So the reason is the instrument for crying. Looks like instrumental इति वयं वदामः. एतत्तु एकः प्रयोगः. तृतीया विभक्त्याः प्रयोजनत्रयम् अस्ति. एतत् प्रथमं प्रयोजनम् अत्र अस्ति. इत्युक्ते इन्स्ट्रुमेण्टल् इति वयं वदामः. तत् क्रिया कर्तुम् इतोपि फेसिलिटेट् करोति. साधकम् इतोपि सुलभतया कर्तुं यम् इच्छति तत्सर्वं तृतीया विभक्त्याम् अस्ति इति एकः प्रयोगः. वयं द्वितीयप्रयोगं पश्यामः. तस्य एवं पश्यामः. स्त्रीलिङ्गस्य कुञ्चिकया. कुञ्चिका इस् की. सो आकारान्तस्य अया भवति. रमा इत्युक्ते रमया इति. इकारान्तस्य भक्त्या इति. भक्ति इति भक्त्या. ई निष्कासयति या तत्र भवति भक्त्या. कुञ्चिका कुञ्चिकया. श्रद्धा श्रद्धया. श्रद्धया कार्यं करोतु. वित् श्रद्धा. वित् श्रद्धा. श्रद्धया कार्यं करोतु इति वयमः. तस्मात् आकारान्तस्य स्त्रीलिङ्गस्य आकारान्तस्य ह्रस्वं कृत्वा या भवति. कुञ्चिका कुञ्चिकया इति भवति. पूजा पूजया. पूजा पूजया. लेखनीभिः. तत्र ऐः इति भवति ईभिः इति भवति. तत्र रामैः इति भवति. तत्र इत्र रमाभिः इति भवति. द्वितीय प्रयोजनं तृतीया विभक्त्याः सह. यु गो along with किमपि along with वक्तव्यं. तृतीया विभक्ति उपयोगं करणीयं. पश्यन्तु अत्र उदाहरणानि पश्यन्तु. सीता पत्या सह वनं गतवती. सह मीन्स् टुगेदर. along with इति वदामः किल. along with इति वयं वदामः. तत्सर्वं तृतीया विभक्त्यां सह इति पदस्य सह कुटुम्बेन. सह कुटुम्बेन अहं तिरुपतिं गच्छामि दर्शनार्थं. सकुटुम्बम् इति भवति. तत् समासे सकुटुम्बं भवति. सकुटुम्बेन. कुटुम्बेन सह सकुटुम्बं भवति. माता पुत्रैः सह स्वग्रामं गतवती. With all his sons he went to the विरामं भवति. सम्मर् वेकेशन् भवतु यत्किमपि भवतु. स्वग्रामं गतवती पुत्रे. सो सह इति प्रयोगस्य तृतीया विभक्ति आवश्यकं. रामः भ्रातृभिः सह अयोध्यां परिपालितवान्.
along with his 3 other brothers, Bhratrabhihi, tasmat bahuvachanam abhavat. Rakarantasya Bhrata iti prathama vibhakti, tasya Bhratrabhihi iti abhavat. Ramah Bhratrabhihi saha Ayodhyam paripalitavan. परंतु सह विशेषतया उपयोगं कुर्वन्ति स्पष्टता भवतुं तत् यत् भवता उक्तं तदपि उत्तमः प्रयोगः प्रौढप्रयोगः इति वक्तव्यं सरलतया अवगमनार्थं सह इति सदा योजयन्ति यदि सह न योजयामः यदा कदापि किञ्चित् अस्माभिः किञ्चित् तस्मिन् विषये ज्ञातव्यम् इन् दिस् इट् इस् आब्वियस् इन् सम् अदर् किञ्चित् क्लेशः भवेत् परन्तु यत् भवता उक्तं सत्यमेव भ्रातृभिः अयोध्यां परिपालितवान् इस् इम्प्लैड् जानन्ति सः इति तत्र अस्माभिः ज्ञातव्यं सत्यमेव मात्र अनन्तरं तृतीयप्रयोजनं विना इति आङ्ग्लभाषायां हिन्दीभाषायां विना इति वदन्ति किल सर्वं समानमेव विना वितौट् दट् इस् अलाङ्ग् वित् दिस् इस् वितौट् फार् बोत् तृतीयविभक्तिमेव उपयोगं करणीयं मात्रा विना शिशोः जीवनं कष्टं भवति शिशुः इति तस्य पदस्य षष्ठी शिशोः उकारान्तस्य गुरुः इति गुरोः इति अस्ति उकारान्तस्य षष्ठी भवति तत् मात्रा विना वितौट् द मदर चाइल्ड विल फाइंड इट डिफिकल्ट टू जीवनस्य कष्टं महाविष्णुः लक्ष्म्या सह क्षीरसागरे निवसति लक्ष्म्या सह स्त्रीलिङ्गस्य प्रयोगः सह तृतीया विभक्ति पिता पुत्रीभिः सह बहिः गतवान् with his daughters he went out along with his daughters he went out antar bahihi antar is inside bahihi is outside Here always saha always comes with tritiya so it describes the noun in tritiya vina also with and without along with without also ubhayatra api tritiya vibhaktiyah प्रयोजनमस्ति तृतीया विभक्त्याः प्रयोजनत्रयम् इन्स्ट्रुमेण्टल् इति तादृशदृष्ट्यापि उपयोगं करणीयं सः इति यत्र वयम् अस्माभिः करणीयं तत्रापि तृतीया विभक्तिः आवश्यकं विना इति यदि वयं प्रयोगं कुर्मः तत्रापि कस्य विना तत् तृतीया विभक्त्यां भवितव्यम् तदपि वक्तुं शक्नोमि न किमर्थम् एतादृशं कृतवान् इति इकारान्तस्य तृतीया कथं भवति इति ज्ञातव्यम् इति अहं दृष्टवान् इकारान्त पुल्लिङ्ग हरिवत् तदर्थमेव रामेण अपि वक्तुम् उत्तममेव सः वदति तत्र सीता रामेण सह वनं गतवती उत्तमं वाक्यं परन्तु अकारान्तस्य मया प्रदर्शितम् अत्र इकारान्तस्य प्रदर्शनं करिष्यामि अहं तादृशमेव पति इति अहम् उक्तवान् अन्यत् किमपि कारणं नास्ति Which side? Both. Both. तस्मात् तृतीया विभक्ति इंस्ट्रुमेंटल भवति सह इति यदि करणीयं तृतीया विभक्ति विना इति यदि करणीयं तृतीया विभक्ति किञ्चित् प्रयोग उत्तमाः अभ्यासाः सन्ति वयं किञ्चित् कुर्मः सप्तषष्टि अधिक एकशतम् सप्तषष्टि अधिक एकशतम् You have gone to the end of the book. कृपया पश्यन्तु तावत् अस्माभिः कवर् कृतम् इति अर्थः अत्र वयं ततः आरम्भं कुर्मः प्रथमं वाक्यं पश्यन्तु बालकाः युवकेन सह क्रीडन्ति with the young boys they are playing युवकेन सह क्रीडन्ति अनन्तरं द्वितीयस्य युवकः अभवत् गजा इति अस्ति तत् वयं कुर्मः 167 169 एतत् उपयुज्य अत्र वक्तव्यं द्वितीयवाक्यं वदतु भवन्तः
क्रमया एव गन्तव्यं. यु डोण्ट् हेव् टु सेलेक्ट्. विल् गो क्रमया एव. मया दृष्टं नैव क्रमया एव. द्वितीयस्य द्वितीयं, तृतीयस्य तृतीयम् एवमस्ति. द्वितीयस्य वदतु भवन्तः. गजाः इति पदस्य किं भवति? बहुवचनं. पश्यन्तु, बहुवचनं. गजाः इति न एकं गजं, गजः. तस्य किं भवति? रामः इति तस्य तृतीय बहुवचनं न हि. गजः, अजः, गजः, गजैः. अकारान्त पुल्लिङ्ग. रामैः, गजैः. एतत्तु उत्तमं वाक्यं न. किमर्थम् एतादृशं? कोऽपि गजैः सह न क्रीडन्ति, ते चट्टीं भवन्ति एव. तस्मात् किमर्थम् एतत् वाक्यम् अस्ति इति अहं न जानामि. गजैः सह न क्रीडन्तु. डोण्ट् प्ले वित् एलिफेण्ट्स्. अनन्तरं पुरुषाः महिले है. तस्य तृतीया बहुवचनं वदतु. स्त्रीलिङ्गस्य आकारान्तस्य तृतीया बहुवचनं न बहुवचनं. महिलाः इति बहुवचनं. महिलाभिः, महिलाभिः. तत्र पश्यन्तु भवती, आकारान्त स्त्रीलिङ्गस्य तृतीया विभक्ति बहुवचनम् एतत्. सो महिलाभिः, महिलाभिः सह गायन्ति. अनन्तरं तत्र द्विवचनम् अस्ति. तत्र भगिनी इति स्वीकुर्वन्तु. एकवचनमेव कुर्मः. भगिनी इति स्वीकुर्वन्तु. न, भगिनी इति गौरी इति तस्य किं भवति? चतुर्थी. इदानीं तृतीया. गौर्या, भगिन्या, भगिन्या, भगिन्या. एकवचनमेव वयम् उपयोगं कुर्मः, द्विवचनं न. भगिन्या इति भवति. अनन्तरं माता, गोविन्दराजमहोदय सः गमिष्यति. अनन्तरं सः भवान् पदस्य तृतीया किम्? भवता. अत्र पश्यन्तु, सर्वम् अस्ति. अनन्तरं पश्यन्तु, भवता. सः भवता सह खादिष्यति. he will eat with you. Kadishyati is future. Bhavata sah with you. He will eat. Maybe breakfast meeting is being fixed. Iti chintayantu. Bhavata sah kadishyati. Karthik? Pustakam nasti. Anantaram Sujata? Na, bhavata. किमर्थम् इत्युक्ते भवान् शब्दस्य प्रातिपदिकः भवत्. भवत् प्लस् टा भवता. भवान् इति प्रथमा विभक्ति. its noun root is bhavat. Hanumat is the root. Hanuman is the prathama vibhakti. Hanumata iti vaktavyam. Nakara na bhavati tatra. That's why you have to know the noun root. Sujata. Saga vadati? Vadatu. Ekanimusham. Sarve. युवाम न भवती इति स्वीकरोतु. भवती इति स्वीकरोतु. भवती इति पदस्य किं वक्तव्यं? भवती इति स्त्रीलिङ्गस्य एकवचनमेव. भवती इति स्त्रीलिङ्गस्य एकवचनं. तस्य तृतीया विभक्ति किं भवति? किम् अस्ति? ईकारान्त भवत् शब्दस्य सेपरेट् अस्ति. अत्र भवति पश्यन्तु, अन्तिमे अस्ति. न न न द्विवचनम्, एकवचनं. भवत्या. भवत्या सह. भवती इति तस्य भवत्या सह. अनन्तरं
वार्तालापं कुर्मः सत्यम् अनन्तरं नायकाः नट्यः इति किम् एकवचनं वा बहुवचनं वा न नटी इति स्त्रीलिङ्गस्य गौरी इत्यस्य गौर्यः भवति नट्यः इति अस्ति नटी इति स्त्रीलिङ्गस्य बहुवचनं नट्यः नटीभिः नटीभिः अवगतं नट्यः इति किं स्त्रीलिङ्गस्य बहुवचनं ईकारान्तस्य नटीभिः अवगतं श्रीधृति जनाः ओदनम् इत्युक्ते रैस् नपुंसकलिङ्गं पुल्लिङ्गवत् किं भवति ओदनेन ओदनेन ओदनम् इत्युक्ते रैस् रैस् சாதம் நல்லா குக் பண்ண சாதம் ஓதனம் நிறைய சார் 40 வேர்டு இருக்கு சார் வேர்டுக்கு மாத்திரமே there are 40 words जनाः प्लूरल् भवतु कस्य तृतीया भवति तस्य पश्यतु इन्स्ट्रुमेंट प्लूरल् वा सिंगुलर् वा ओदनम् इति जनाः खादन्ति ओदनम् एकवचनं वा बहुवचनं वा ओदनेन तत्र कर्ता भवतु कर्ता बहुवचने भवतु अत्र करणम् इट् इस् काल्ड् करणम् तृतीया विभक्ति इस् काल्ड् करणम् करणं तु एकवचने अस्ति करणस्य किं लिङ्गम् अस्ति किं वचनम् अस्ति तादृशं तृतीयां वदतु अवगतम् भवान् अहम् एतो न आवश्यकं द्वितीया भवति एते इति स्वीकुर्वन्तु बहुवचनं एते एते एतैः एतैः सह एतैः सह अनन्तरं पाण्डवाः कौरवैः सह किमर्थमित्युक्ते बहुवचनं कौरवैः सह युद्धम् अकुर्वन् अनन्तरं शालिनी शोभया सह रमा रमया शोभा इति एक स्त्रीलिङ्गस्य आकारान्तस्य दीर्घं ह्रस्वं कृत्वा या इति वक्तव्यं शोभया श्रद्धया मया उक्तं किल अनन्तरं भगिनी वदतु श्वश्रूः नो I think वद्वा भवति वा वद्वा वद्वा भवति किञ्चित् एतत् स्त्रीलिङ्गस्य वद्वा धेनु धेन्वा तादृशं वद्वासः धेनु शब्दवत् धेन् स्वशुरः इस् फादर् इन् लॉ स्वश्रूः इस् मदर् इन् लॉ रामः तत् अकारान्त पुल्लिङ्ग बहुवचनं तस्मात् कपैः कपि ओ कपि कपि एतत् तु कपि हरिवत् कपिभिः कपिभिः सारी कपिभिः कपयः किल कपिभिः मंकी कपिभिः सह अनन्तरम् एतत् सर्वं यदि वयं प्रयत्नं कुर्मः किञ्चित् शब्दस्य एवं भवति तदर्थमेव अहं कुर्वन् अस्मि नो चेत् भवन्तः कष्टं भवति किल तदर्थमेव अनन्तरं पेज् 169 पश्यामः 69 तत्र विना इति प्रयोगः इदानीम् इन्स्ट्रुमेण्टल् प्रयोजनस्य विषये अस्माभिः कृतम् इदानीं विना इति अस्ति तस्य प्रयोजनं मिहिरः आरभ्य लक्ष्मणः
Urmilaya Vima. Milaya. La will become La. Urmilaya. Vanam Gatavan. Without Urmila only he went to the forest. Mahodaya Bhavan Vaktam Ichchati Bhavan. Bhojanam. Lavanena. Without salt. See, lavanasya bhavaha lavanyam. If you don't eat food, you will not have life in you. I mean, if you don't take salt, you will not have. That's why lavanasya bhavaha lavanyam. You will get only if you take a little bit of salt. Josh will be there. Otherwise, it will not be there. That's why lavanasya bhavaha lavanyam. Actually. Lavanyam is juice. उत्स प्रोत्साहेन वयं भवामः किल तदेव लावण्यम् इति अनन्तरं भवान् वदतु वृद्धः दण्डेन विना न चलति अनन्तरं सः अहं पदस्य किं तृतीया विभक्ति अहम इति मया सह along with me अहम पदस्य द्वितीया विभक्ति मया अहम आवां वयम एवमस्ति एतत् सर्वं मया अहम सह मया विना कुत्रापि न गच्छति I will shadow him wherever he goes अनन्तरं छात्रः हलेन कोलाहलम् इत्युक्ते किम् कोलाहलम् इत्युक्ते किम् मेकिंग ट्रबल शाउटिंग एवं तत्र छात्राः उत्तमाः छात्राः कोलाहलेन विना कार्यं कुर्वन्ति ते छात्राः न इति अहं मन्ये कुचेलः विना चनकान अकादत न शोभते सभा अध्यक्षेन विना न शोभते विदाउट द प्रिसाइडिंग इट डजंट शोभा नास्ति न शोभते अनन्तरं देशः भक्तः भक्ताः भक्तैः देशभक्तैः विना न शोभते अनन्तरं राम अकारान्त किल रामः वत् स रामैः देशभक्तैः न अटन्ति वाहने बहवः वाहनेन विना बहिर्न अटन्ति परिस्थिति एषा अभवत् अनन्तरं 171.4 going here and there. That's why transport corporation is called Paryatan. Delhi Paryatan something it is called, na? Paryatan is going all over the place. That's what transport, na? Guravah Parishramena Patayanti. With a lot of effort he teaches. Guravah Parishramena Patayanti. Tatra Guravaha Bhagavaha Santi. Parantu Parishrama tu Ekavachanam. Tasmat tat Karanasya Vishe Chintam na karo. Karta Vishe Anyat. Sukena Vasamaha. Saurima irkalam. Sukamma. Sukena Vasamaha. Bhavati vadatu. Ashwaha Vegena Davati. Akshara. Aham. Illa strilinga illa. Akaranta strilinga. Tasmat dirghasya hrasvam krutva Jagurukataya
जागरूकतया केयरफुली जागरूकतया रामकुमार महोदय भवन्तः दुःखेन न उपविशन्तु भवान् वदतु मातरः बालकान् प्रीत्या प्रीत्या पालयन्ति प्रणम भक्त्या देवं प्रणम अर्जुनः आश्चर्येण नपुंसकलिङ्गं तस्मात् पुल्लिङ्गवत् आश्चर्येण विश्वरूपं दृष्टवान् कुतूहलेन कुतूहलेन न कुतूहलेन मकार नपुंसकस्य भवति कुतूहलेन पुस्तकं पुस्तकमेन न वदामः पुस्तकेन कुतूहलेन. See, if we keep reading Sanskrit, tongue will become very clean. Twisting sarvam samichnataya bhavati. Kutuhalena. Yuyam alasyai napatat. Alasyena. Napumsam alasyam iti napumsakam. Laziness. Yes. Alasyena. See, napumsakalingam pullingavat. Tritiya vibhakti arabhya. आलस्येन न न न न न न नकर if there is a not in the beginning there is I said there are 39 rules atkupwang iti ekam sutram asti anantaram bahuni samanapade samase nyat sarvam asti tatra 39 rules are there. It's very complicated. तस्मादेव यदा कदाचित् मम सदा एवं भवति तत्र अक्कुप्वाङ् इति प्रथमः अस्ति अनन्तरं रोरसमानपदे इति अस्ति अनन्तरं इफ् इट् इस् इन् आल् देट् इस् देर् तस्मिन् विषये न चिन्तयन्तु इदानीं न चिन्तयन्तु तस्मिन् विषये अनन्तरम् एतत् पञ्चमं वयं कण्टिन्यू कुर्मः पञ्चमं धैर्यं धैर्येण आदरः न न द्वितीय 1 2 सैड् वैस् आदरेण अनन्तरं न न सन्तोष 1 2 3 4 इट् इस् कमिङ्ग् लैक् दट् सन्तोषेण अपेक्षया ह्रस्वं कृत्वा या करणीयम् अपेक्षया ईर्ष्यया Ya will become ya, then one more ya will come. With irsha, jealousy. Irsheya. Yakarasya dvivaram bhavati tatra. Tatha vayam arambham kurmah. Bhavan. Irsha bhavat anantaram. Tyagah. Tyagena. Balam. Balena. Jarjah. Kopena. Anantaram Sridriti. कोपः अनन्तरं पूर्णतया आकारान्तस्य ह्रस्वं कृत्वा या भवति पूर्णतया अनन्तरं भवन्तः सर्वे भवत्यः सर्वे सरलतया वाक्यं वदन्ति इदानीं सरलतया जल्पनम् इस् muttering, you know. Jalpanam na karotu. Don't keep muttering. Small talk. Jalpanam to muttering. Nobody monang India irukkiradhu Tamil. Tatheva bhavati. Govindraj. Jalpanam anantaram vartalapah. Vartalapena. Anantaram Sucharutaya. Sucharutaya. Sucharutaya means, I think Charu is good Sucharu. I mean, I will have to check and tell you.
विश्वासेन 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 अनन्तरं आचरणेन आचरणेन द्वितीय नकार will be there, it will not be nakara. प्रथम नकार is na will become na. अनन्तरम् अत्र प्रारम्भं कुर्मः. शक्त्या शक्त्या अनन्तरं नीत्या नीत्या एव नीतिः नीत्या प्रीत्या प्रीतिः प्रीत्या प्रीत्या पश्यन्तु वयं वदामः किल प्रीत्या पश्यन्तु प्रीति प्रीत्या भीतिः भीत्या भीतिः भीत्या स्तुतिः स्तुत्या सर्वं समीचीनतया भवति तत्र स्तुतिः स्तुत्या अस्तु अनन्तरम् एतत्तु बहु उपयोगाय भवति नञ् तत्पुरुषसमासः इति वदन्ति वयं सर्वं जानीमः तत् केवलं प्रदर्शयामि कथं भवति इति पश्यन्तु न धर्मः नाट् नाट् न इस् नाट् न धर्मः अधर्मः it's actually a karmadhara actually it's a tatpurusha it's actually a special tatpurusha nai tatpurusha iti vadanti na krurah that's why he is akrurah he is not krura is cruelty pashyantu angila bhashayam cruelty iti vadamah tat krurah na krurah akrurah sah akrurah sah sadapi krurateya kimapi na karoti akrurah न शक्तः अशक्तः न सत्यम् असत्यं न साधु असाधु असाधु कार्यं न करोतु असाधु न साधु असाधु न भावः अभावः तत्र अभावः there is no bhava in that अभावः वृष्ट्याः अभावः इदानीं वृष्ट्याः अभावः इत्युक्ते वृष्ट्याः भावः नास्ति इति न विद्या अविद्या नाट् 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 सर्वम् आ इति भवति अस्मिन् पङ्क्त्याम् अन्यस्मिन् पङ्क्त्याम् अन्यथा भवति किञ्चित् तत्र पैटर्न्स् अस्ति न विनय अविनय न विनयः अविनयः किमपि भवतु न लक्षण अलक्षण एतत् सर्वं यदि पश्यन्ति न इति तस्य अनन्तरं किं भवति इत्युक्ते हलन्ताः सर्वं हलाः व्यञ्जनाः कान्सोनन्ट्स् एतत् सर्वं व्यञ्जनाः ध ख क स अगेन स भ वकार व अनन्तरमेव इ व एव आरम्भः सर्वं व्यञ्जनाः हलाः इति हलाः इति वक्तुं शक्नुमः ल यदि न इति एतस्य अनन्तरं हल् भवति एतत् न आ कुर्वन्तु यदि इद अनन्तरं अच् भवति इत्युक्ते all the vowels आ आरभ्य औ पर्यन्तं तर्हि न इति तस्य न इस् इन् प्लस् अ तस्य उल्टा कर्तु अन् कुर्वन्तु तावदेव न किमर्थं न इत्युक्ते न इत्युक्ते इन् प्लस् अ इस् इक्वल् टु न यदि नञ्च तत्पुरुषस्य तदनन्तरं कान्सोनन्ट्स् भवति साक्षात् एतत् त्यजतु एतत् उपयोगं करोतु यदि तस्य अनन्तरं तत्र वावल्स् भवति एतस्य अत्र स्थापयतु अन् भवतु
प्याटर्न् तावदेव यदि वयं प्याटर्न् जानीमः कर्तुं शक्नुमः पश्यन्तु उदाहरणानि इदानीम् अहङ्कारः इति अकारे आरम्भं भवति ओवल् अच् भवति तस्मात् अन् कुर्वन्तु न इति तस्य अन् कुर्वन्तु very close. See how expressive this language is. To say very close, you say mama graham anati dure asti. Anati dure asti means na dure nasti, samipe eva asti. Anati dure asti is a proud prayoga to evam bhavati. Anati duraha. Na adihi anadihi. Na icha अनिच्छनपि वार्ष्णेय बलादिव नियोजितः इति भगवद्गीतायाम् अस्ति. अनिच्छन् न इच्छा इस् अनिच्छा. अनिच्छनपि वार्ष्णेय बलादिव नियोजितः इति तृतीय अध्यायम् अस्ति. अनिच्छा. अनुपमा इति भवता तत् अत्र भवति न उपमा तत् अन् इति उपसर्ग अनु इति उपसर्गः न प्लस् उपमा देयर इस् नो कंपैरिजन फॉर हर. तस्मादेव सा उपमा अभवत्. निरुपमा अनुपमा सर्वं समानमेव. निरुपमा इति तत्र उपसर्गः अस्ति. अनुपमा इति उपसर्गः न. अनु इति उपसर्गः न प्लस् उपमा अनुपमा. भवता पृष्टं विस्मृतवान् वा न जानामि. तद् विसर्गः न अत्र अस्ति. न उपमा अनुपमा. एतत् अनु विसर्गः न. अनु तावती विसर्गः. अनु यदि विसर्गः भवति अनु प्लस् पमा. पमा इति किमपि पदं नास्ति. अनु प्लस् पमा न. अन् प्लस् उपमा. तादृशम् अस्माभिः ज्ञातव्यं किञ्चित्. Again look at the power of expression. Many is told by saying not one. Aneka is na ekah. One no. More than one. Iti vayam vadamah kila anekah. Na ekah anekah. Na aikyah anaikyah. It's not something which is तत् बहु उपयोगाय भवति. नञ् तत्पुरुष समासः इति. यदि नञ् अनन्तरं हलः भवति अकारस्य उपयोगं कुर्वन्तु. यदि तत्र अच् भवति आरभ्य औ पर्यन्तं तत् अन् कृत्वा योजयतु. तदेव अनादि अनन्त अनहङ्कार अनतिदूर सर्वं तादृशं भवति. अवलक्षणः इति विसर्गस्य तत् अव इति उपसर्गः अस्ति. सी उपमा पश्यतु. उत्तमः प्रश्नः. पश्यन्तु अत्र उपमा इति अस्ति. उपमा is one who has a comparison. Now I want to name my daughter as somebody who cannot be, she is beyond comparison. द्विधा कर्तुं शक्नुमः. तस्य नञ् पुरुषस्य उपयोगं कुर्वन्तु. Then it will become anupama. No chet nir iti upasargah asti prefix. Tat upayogam kuruntu nirupama bhavati. Arthah tu samanam. So vilakshana is with the upasarga. Avilakshana is adding one more upasarga on the top of it. You can add two also. Tattu anyat. समान अर्थः परंतु रूट तो अन्यत् भवति. मार्गः तो अन्यः. अवलक्षण सॉरी अवलक्षण विलक्षण अथवा अवलक्षण. अनुराधा द्रष्टव्यं. झटिति मया किञ्चित् दृष्ट्वा एव न दृष्ट्वा वक्तुं तत्र इट् केन् बि वेरि मिस्लीडिङ्ग्. यु हेव् टु बि वेरि केर्फुल्. अनुराधा दृष्ट्वा एव मया वक्तव्यमस्ति. तस्य प्रातिपदिक किं कुतः आगतम् इति दृष्ट्वा एव वक्तव्यम्. ऐ एम् नाट् अ संस्कृत पण्डित्. 24/7 संस्कृतचिन्तनं नास्ति. पूर्वस्मरणात् अहं संस्कृतं पाठयन् अस्मि इदानीं. किञ्चित् यत् मया अधीतं तत् किञ्चित् उपविश्य मया कर्तुं शक्यते. किञ्चित् अहं न जानामि अनुराधा कथं भवति इति. अनुराधा न तत् तावत् अहं जानामि. तत् अनुराधा न अन्यत् किमपि. न अत्र अन्यत्र. न अत्र अन्यत्र.
एतत् बहु उपयोगाय भवति सम्भाषणार्थं वा यत्र कुत्रापि वयं पठामः अवगम्यते। अनन्तरं बहुवारं मया एतस्य पदस्य उपयोगं कृतं तादृशं भवता पृष्टमपि च एकवारं लैक् दिस् लैक् देट् लैक् वाट् इति अस्ति किल is it not indeed like that? Is it all is it not don't you think it is like that? Tatra kila iti vayam upyogam kurumaha. Atra idrisha means like this, tadrisha dure, tadrisha like that, kidrisha prashna kakarasya prashna bhavati, kidrisha like what evam bhavati idrisha. परंतु अत्र ईदृशः इति इट इज ऑलरेडी पॉइंटिंग टू समथिंग विशेषण पदं भवति तस्मात् विशेष पदं दृष्ट्वा लिंगस्य इत्यादिकम् अस्माभिः करणीयं तत्रैव किञ्चित् जागरूकतया अस्माभिः करणीयं कानिचन उदाहरणानि अहं प्रदर्शयामि अत्र पश्यन्तु एतत् नपुंसकलिङ्गं प्रथमा विभक्ति तस्मात् एतदपि नपुंसकलिंगे प्रथमा विभक्त्यां मया कृतम् ईदृशं पुस्तकं किमर्थमित्युक्ते एतत् नपुंसकलिंगं प्रथमा विभक्ति एतदपि विशेषणपदः इट इज पॉइंटिंग टू समथिंग सो इट शुड कन्फर्म टू द प्रॉपर्टी ऑफ दैट समथिंग एतत् तु अब्जेक्टिव भवति विशेषणपदं तस्मात् विशेषपदं दृष्ट्वा तस्य लिंगस्य वचनस्य विभक्त्याः किम् अस्ति इति दृष्ट्वा तत् अनुसृत्य एतत् करणीयम् So pustakam idrisham pustakam kutra milati? Where will I get this kind of a book? Evam atra tritiya vibhakti mitram iti napumsakalingasya अथवा मित्रः इति पुल्लिङ्गस्य वा भवतु तस्य तृतीया विभक्ति इदम् इदानीं रामेण इति अस्माभिः ज्ञातं किल सो मित्रेण ईदृशेन मित्रेण तदपि तृतीया विभक्ति इदानीं तथैव किञ्चित् कीदृशं कार्यम् इति कार्यम् इति नपुंसकं तस्मात् कीदृशं कार्यं करोति कीदृशः कार्यं न वक्तव्यं कीदृशं कार्यं करोति इति वक्तव्यं किमर्थम् इत्युक्ते समानतया भवितव्यम् ईदृशं समीपे इन् दिस् काण्टेक्स् यत्र कुत्रापि तादृशम् इत्युक्ते अन्यत्र पश्यन्तु गतमासम् अहं टोकियो नगरं गतवान् अहं न गतवान् केवलं वाक्यमेव वदामि चिन्ता मास्तु अहं कदापि टोकियो न गतवान् एव तस्मात् केवलं वाक्यमेव गतमासम् अहं टोकियो नगरं गतवान् नौ ऐ एम् रेफरिङ्ग् टु देट् तादृशं स्वच्छं नगरम् इतः पूर्वं न दृष्टवान् एव तत्तु असत्यम् अहं कदापि टोकियो न दृष्टवान् एव तथापि वाक्यं वदामि उदाहरणार्थं तादृशं स्वच्छं नगरम् इतः परम् अत्र पश्यन्तु नगरम् इति नपुंसकलिङ्गं तस्मात् एतस्य एकम् अब्जेक्टिव् अस्ति तदपि नपुंसकलिङ्गे अस्ति अन्यः अब्जेक्टिव् भवति तदपि नपुंसकलिङ्गे अस्ति सर्वं समानतया भवितव्यं तादृशं स्वच्छं नगरम् इतः पूर्वं न दृष्टवान् इतः पूर्वम् इतः परम् एवं कर्तुं शक्नुमः राधा एकस्मिन् सम्मेलने पञ्चजनान् मेलितवती नाट् मिलितवती मेलितवती तादृशानां जनानाम् एतत्तु सप्तमी एतत्तु षष्ठी बहुवचनं रामस्य रामाणां षष्ठी बहुवचनं तस्मात् एतदपि षष्ठी बहुवचनं तादृशानां जनानां संपर्कं वर्धयितुं सा इच्छति शी वांट्स टू डेवलप कांटेक्ट विथ सच पीपल सच काइंड ऑफ पीपल तादृशानां जनानां संपर्कं वर्धयितुं सा इच्छति माता पुत्रीं पृष्टवती पुत्र्याः उदरवेदना अस्ति इति चिन्तयन्तु सो माता पुत्रीं पृष्टवती भवती कीदृशम् अल्पाहारम् अद्य प्रातःकाले स्वीकृतवती इति दस् इति मीन्स् दस् वित् इन् कोट्स् अस्ति किल तस्मात् इति इति तस्य समापयामि शी आस्क्ड दस् भवती कीदृशम् अल्पाहारम् आहारं मीन्स् 4 स्क्वायर मील अल्पाहारम् इस् टिफन्
Tindi. Tindi is alpaharam. Alpaharam. Na, alpaharam prayoge, sambhashane va prayoge alpaharam ityukte lagu aharam ityukte breakfast iti niyamah asti. Little iti api arthah asti. Atra eta ritya aham upyogam kurvan asmi. नास्ति एव स कोऽपि पृष्टवान् नास्ति अहम् अस्माकं किञ्चित् अवगमनं भवति तदर्थमेव तत्र कोट्स् नास्ति क्वश्चन् मार्क् नास्ति किमपि नास्ति सर्वं तत्र अवगम्यते क्वश्चन् मार्क् न आवश्यकम् इति अस्माकं पद्धतिः एषा एव These punctuation marks are not required. The only punctuation marks संस्कृत भाषायाम् अस्ति चेत् स्वरितम् अनुदातम् एवं स्वरस्य एव उदात अनुदात स्वरितयोः मार्क्स् अस्ति तावदेव अन्यत् किमपि नास्ति सेण्टेन्स् आन् भवती कीदृशम् अल्पाहारम् अस्ति प्रातःकाले स्वीकृतवती भवान् वदतु भवती कीदृशम् अल्पाहारम् इस् लिटिल् फुड् अद्य प्रातःकाले स्वीकृतं how much to eat how अद्य प्रातःकाले means today morning स्वीकृतवती means took स्वीकरोतु what kind of a food what kind of a breakfast did you have today morning प्रश्नः किल एतत्तु कीदृशं how does it fit into the yeah like what kind of a food like what tiffin I mean literally you should not translate like this it's a context expression based it expresses differently. Kim Kaditavan means a plain question. What kind of a food did you have? Kimartham is more suitable. No, Kimartham means why. Question is not why. You must have breakfast. You had a wrong breakfast. That's why your stomach ache. Tatra Kimartham iti na. Matam ichati alpaharam kadatu iti. Parantu junk food ma kadatu iti. So, Kidrisham itikte, what kind of a food? It is a different expression. Kim itikte, what did you take? Tatra emotion adhikam asti. Tateva. Anantaram. Tasya Krishna Bhaktihi iti Strilingasya Pratama Ekavachanam. Tasmat Kidrisha iti abhavata. Pratama Strilingasya Pratama Ekavachanam. तस्मात् एतदपि स्त्रीलिङ्गस्य प्रथमा एकवचनम् अभवत् कीदृशा इति वक्तुं कष्टं भवति that will become tadrish mahilayaha tadrishyaha mahilayaha like that satya gata mase in the last month mase gata masam api ubho api samanataya prayogam kurvanti tatra asti ubho api asti gata masam ati vaktum shaknumah gata mas see kechanaha kartu pratidinam dine evam vadamah kila gata mase ubho api samichinameva gata mase api samichinam anantaram antima prayogah kasya it is very difficult. I mean, what it means is his bhakti towards Krishna is something which cannot be explained. It's very difficult to explain what kind of a bhakti he has, because it is so good. It is so good and so genuine and all that. Katham va maya vaktum shakyate na shakyate. Iti artha. Tatra bhavasya adhika bhavasya tatra asti. There is a lot of emotion in this. Vaktum.
हाँ तुमन्तप्रयोगः वक्तुम्. And we are using vaktum because the desire is there to express, but it's very difficult. Vaktum kashta. I cannot put it into words because it's beyond all that. अस्तु अन्तिमप्रयोगः तत् अनन्तरं वयं समापयामः एतादृशस्य तत्र यतः अतः इति therefore यतः अतः because and therefore समानतया बहु सुलभतया अस्माभिः अहं विमानेन देहलीं गतवान् राजेशः अहं विमानेन देहलीं गतवान् यद् भवता उक्तम् अतः शीघ्रं गतवान् therefore I reached fast अतः पुत्री उदरवेदनाम् अनुभवति अतः पाठशालां न गच्छति स्टमक पेन उदरवेदनाम् अनुभवति तस्मात् अपि वक्तुं शक्नुमः अतः तस्मात् समानम् तत्तु अन्यत् अतः तस्मात् बोथ आर सेम both means therefore tasmat also means therefore atah also means therefore ubopi upyogam kartum shaknumah tasmat api vaktum shaknumah छात्राः प्रतिदिनं सम्यक् क्रीडन्ति अतः सम्यक् निद्रामपि कुर्वन्ति good sleep kids play enough and then have good sleep now atah iti therefore you reverse the sentence because will happen पश्यन्तु अहं शीघ्रं गतवान् यतः विमानेन देहलीं गतवान् because I went by air same sentence itah vayam vadamah because instead of therefore we will say because the order gets reversed samanate prayah vayam janimah eva tasmin vishaye पश्यन्तु छात्राः सम्यक् निद्रां कुर्वन्ति द्वितीय विषयस्य प्रथमं स्थापयामि अत्र द्वितीय विषयः किम् अस्ति तत् प्रथमः विषयः भवति इदानीं the students are sleeping well because they also play well there we said they played well therefore they slept well एतस्य एवं कुर्मः चेत् यतः भवति छात्राः सम्यक् निद्रां कुर्वन्ति यतः प्रतिदिनं सम्यक् क्रीडन्ति पुत्री पाठशालां न गच्छति यतः उदरवेदनाम् अनुभवति I have just reversed it कामा एतत् सर्वं न आवश्यकम् इति इदानीं तत् for our use I can do all that संस्कृतभाषायाम् एतस्य punctuation marks नास्ति एव न आवश्यकमेव that one line single line is what that is end of a vakya two lines is end of a section evam asti padasya vakyasya iti evam asti what is it called viramah iti vaktum shaknumah avasana athva avasana iti api vaktum shaknumah No other punctuations are not like the only punctuations are the Vedic marks one double line swarasya udata anudata Swarita. even this line is also not No, it's a line avashyakam. Aham shigram dehalim gatavan. Why? Yatah vimanena gatavan. Because I went by air. So yet atah upayogam krutva vaktum shaknumah. Yatah upayogam krutva api vaktum shaknumah. Atra aham samapayami. So like atah tasmat